साय नमः। श्री श्री वैद्यनाथो विजयते तरां करोतु सा नः शुभहेतुरीश्वरी। शुभानि भद्राण्यभिहन्तु चापदः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपति महानुभावानाम् आदेशानुपालनं पुनश्च प्रोफेसर दिलीप कुमार झा CCDC महोदयानां निर्देशानुपालनं प्रकुर्वाणोऽहं गिद्धोरस्थ श्री रावणेश्वर संस्कृत महाविद्यालयस्य प्रभारी प्रधानाचार्यः देवर्षिनाथ पाण्डेयः निर्देशमनुसृत्य ऑनलाइन कक्षा संचालन प्रसंगे समुपस्थितो मधुना तत्र कक्षा संचालन क्रमे छात्राध्यापन प्रसंगे अद्य एतत् पूर्वाध्यापन विषयः एव इदानीं समुपस्थाप्यते। तत्र च उपशास्त्री कक्षायाः पाठ्यग्रन्थत्वेन कविकुलगुरु महाकवि कालिदास विरचितं रघुवंश महाकाव्यम् इदानीं उपस्थाप्यते। द्वितीय सर्गस्य प्रसंगः। द्वितीय सर्गस्य प्रसंगक्रमे अद्य प्रथम तावदयं श्लोकः पठ्यते। सौपल्वलोत्तीर्णवराहयूथान्यावासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितशाद्वलानि श्यामायमानानि वनानि पश्यन्। सौपल्वलोत्तीर्णवराहयूथान्यावासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितशाद्वलानि श्यामायमानानि वनानि पश्यन्। अत्र व्याख्यालेखनात् पूर्वं प्रसंगोपस्थापनं कार्यं। तत्र अयं श्लोकः कविकुलगुरु कालिदास विरचितस्य रघुवंश महाकाव्यस्य द्वितीय सर्गात् समुद्धृतः। द्वितीय सर्गे च तत्र वने यदा राजा दिलीपः नंदिनीं चारयति पुनश्च दिनान्ते निलयाय गन्तुम् उद्यतो भवति तदानीं वनस्य कीदृशी शोभा संजाता, वनस्य तदानीं का स्थितिः, कीदृशी शोभा, कीदृशी तत्र वनस्य रमणीयता वर्तते, तामेव वन्यशोभां पश्यन् राजा दिलीपः सायंकाले ततः परावर्तते तदेवात्र वर्णयति।
प्रथमम् अन्वयः सः पल्वलोत्तीर्ण वराहयूथानि आवासवृक्षोन्मुखबर्हिणानि मृगाध्यासित शाद्वलानि श्यामायमानानि वनानि पश्यन् सन् यजौ। यजौ अत्र क्रियापदं वर्तते लिट्लकारस्य। व्याख्याक्रमश्च अत्र सः राजा दिलीपः भूपतिः दिलीपः पल्वलेभ्यः अल्पजलाशयेभ्यः उत्तीर्णानि निर्गतानि वराहानां शूकराणां यूथानि समूहाः कुलानि येषु तानि तथोक्तानि पल्वलोत्तीर्ण वराहयूथानि। अत्र श्लोके वनानि तो वनानि इत्यस्य विशेषणत्वेन पल्वलोत्तीर्ण वराहयूथानि आवासवृक्षोन्मुखबर्हिणानि मृगाध्यासित शाद्वलानि श्यामायमानानि एते चत्वारः समस्त शब्दाः विशेषणत्वेन महाकविना प्रयुक्ताः। कीदृशानि वनानि पल्वलोत्तीर्ण यूथानि वराहयूथानि वनानि। कीदृशानि वनानि पुनः आवासवृक्षोन्मुखबर्हिणानि वनानि। पुनः कीदृशानि वनानि तो मृगाध्यासित शाद्वलानि वनानि। पुनः कीदृशानि वनानि श्यामायमानानि वनानि। एतादृशानि वनानि पश्यन् सन् राजा दिलीपः जजौ जगाम गतवान्। तदेवात्र कथयति व्याख्याक्रमः विदितव्यं यत् सः राजा दिलीपः पल्वलेभ्यः अल्पजलाशयेभ्यः उत्तीर्णानि निर्गतानि वराहानां शूकराणां यूथानि समूहाः कुलानि येषु तानि तथोक्तानि वनानि। पुनः आवासस्य निवासस्य वृक्षाः पादपाः ते आवासवृक्षास्तेषाम् उन्मुखाः आवासवृक्षगमन आवासवृक्षप्रापणोन्मुखाः अभिमुखाः इति आवासवृक्षोन्मुखाः। बर्हिणाः मयूराः मयूराः सन्ति। पुनश्च मृगैः हरिणैः अध्यासिताः अधिष्ठिताः शाद्वलाः हरिततृणप्रदेशाः येषु तानि तथोक्तानि श्यामायमानानि कृष्णीभूतानि श्यामवर्णत्वेन मन्ये तदानीं वनानि श्यामायमानानि जातानि। श्यामायमानानि कृष्णीभूतानि एतादृशानि वनानि काननानि पश्यन् अवलोकयन् सन् जजौ जगामो। जजौ स राजा दिलीपः कथनस्य अस्य श्लोकस्य अयमेव अभिप्रायः अयमेव भावः श्लोकस्य वर्तते यत् तदानीं
स राजा दिलीपः जेषु वनेषु स्वल्प जलाशयेभ्यः सूकरकुलान् निस्सरन्ति। जेषु वनेषु, जहाँ पर वनों में स्वल्प जलाशयेभ्यः छोटे छोटे जलाशयों से तालाबों से सूकरकुलान् निस्सरन्ति। वराह सूकर को कहते हैं। तो सूकरों का यूथ जो है, समूह जो है, वहाँ से निकल रहा है छोटे छोटे तालाबों से। जेषु च निज निवास वृक्षान् प्रति मयूराः उन्मुखा सन्ति। जेषु च निज निवास वृक्षान् प्रति, अपने निवास स्थान जो वृक्ष हैं उन वृक्षों की ओर जाने के लिए मयूराः उन्मुखा सन्ति। जेषु च मृगाः हरित घासेषु उपविशन्ति। जेषु च हरित तृण प्रदेशेषु, और जहाँ पर हरित तृण का जो स्थान है, हरे हरे घास का जो स्थान है, वहाँ पर मृगाः उपविशन्ति। मृगाः यत्र उपविशन्ति। तानि श्यामी भूतानि वनानि तानि श्यामी भूतानि वनानि श्यामायमानानि वनानि पश्यन् राजा दिलीपः तदानीं वसिष्ठाश्रमं प्रति जगामो। वसिष्ठाश्रमं प्रति गतवान्। अत्र श्लोकस्य तावत् मातृभाषायाम् अर्थः ईदृशः कि उस समय राजा दिलीप वन में गोचारण, दिन भर गोचारण करने के पश्चात, गाय को, नंदिनी को चराने के पश्चात, जब शाम में वन से अपने आश्रम की ओर, अपने निवास स्थान की ओर जब लौटते थे, उस समय का वहाँ का दृश्य जो था कैसा था? तो उस समय का वहाँ का दृश्य जो है वह राजा दिलीप छोटे छोटे तालाबों से निकले हुए जंगली सूकरों के झुंड वाले बराहयोथा ने अपने निवास वृक्ष पर ऊपर की ओर देखते हुए मयूर वाले और मृग वन में जहाँ पर जिन पर बैठे हैं, ऐसे हरे हरे तृणों से युक्त जो वह प्रदेश था, स्थान था, वन्य स्थान जो था, उस स्थान वाले, अतः सर्वत्र जो है श्यामायमान वनों को देखता हुआ राजा दिलीप वहाँ से प्रस्थान करने लगे। वहाँ से राजा दिलीप प्रस्थान करने लगे। संस्कृत में इसका भावार्थ हम ऐसा करेंगे, तत्र संस्कृते अस्य श्लोकस्य भावार्थः एतादृशः अवगन्तव्यः। तदानीं यदा हि नन्दिनीं चारयित्वा राजा दिलीपः तदानीं वनात् प्रस्थानं चकार प्रतस्थे। तदानीं कीदृशी वनस्य शोभा आसीत् तदेवात्र श्लोके महाकवि कालिदासः कथयति। तदानीं वनात् वसिष्ठाश्रम परावर्तन समये वनाद वसिष्ठाश्रम परावर्तन समये स्वभूपति राजा दिलीपः तदानीं
येषु स्थानेषु स्वल्पजलाशयेभ्यः शूकरकुलानि निस्सरन्ति। पुनश्च येषु स्थानेषु च निज निवास वृक्षान् प्रति निज निवास भूत पादपान् प्रति मयूराः उन्मुखा सन्ति गन्तुं। पुनश्च येषु स्थानेषु च मृगाः हरिततृणप्रदेशेषु उपविशन्ति स्म। एतादृशानि तानि वनस्य श्यामायमानानि श्यामीभूतानि कृष्णीभूतानि तानि वनानि अवलोकयन् तदानीं वसिष्ठाश्रमं प्रति राजादिलीपः जगामो। तदानीं गतवान् समिति।